ॐ हरि ॐ प्रणम्य शिरसा देवं गौरीं पुत्रं विनायकं भक्तावासं स्ने नित्यम् आयुकामार्थसिद्धैः। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिण्डाक्षं गजवस्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्णं तथाष्टमम् नवम भालचंद्रम च दशम तु विनायकम एकादशम गणपतिम द्वादशम तु गजाननम द्वादशैतानि नामानि त्रिसन्ध्यं य पठे नरः न च विघ्न भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत गणपति स्त्रोतं षड्भिर्मास्ये फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयाः। अष्टभ्यो ब्राह्मणेभ्यो लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वाग्रेसस्य प्रसादतः। श्री गणेश भगवान की जय।